श्री रामचंद्र प्रेमाष्टक श्यामाबुदा पामरविंद विशाल नेत्र बंधु का पुष्प सदृश धर पाणी सीता सहाय मोदी धृतचापवाणं रामं नमः शीर्ष रमणीय वेशम पटु जलधरधीराध्वानम चापम पवनादमेकं बाणमा कृषय तुण अभियावचनदायी सानुज सर्वतो में रणहता दनुजेन्द्रो रामचन्द्रः साहाय्यः दशरथाकुलदीपोऽयं बाहुप्रतापो दशवदनासकोपः सालिताशेषपापः कृतसुरारिपूतापों नन्दितोनेकां भूपम् वेगत तिमीरा पंक रामचन्द्र सहाय कुवला यद लन्ही ला कामिता तथा प्रदोमे कृत मुनि जन रक्षो रक्षसामे कहन्ता अपरिता दूरितो असौ नाम मात्रेण पूंसा मखिलासुरा नृपेन्द्र रामचंद्र सहाय असुराकुलाुरा सांोज भानु सुरा निक गृणीरमेरघूितागुण सीमाघो कधाम शतादमिता मुनिन्द्र रामचन्द्रः सहायः कुशीकनयागं रक्षिता लक्ष्मणाढयः पवनशरणिकाय क्षिक्षिप्तमारीचमायः विदलिता हर्चापोमे दिनीनन्दनाय नयनकुमुदचन्द्र रामचन्द्रः सहाय पवनतनयहस्तयस्तपा दाम्बूजातमां कलश भवचोभिः प्राप्ता महेन्द्राधनवाम् अपरिमिता शरोगी पूर्णा तु निरधीरो लघु निहता कपिन्द्र रामचन्द्रः सहाय कनका विमलकान्तया सीतया लिङ्गिताङ्गनिमनुजवरेण्यः स्वजननी करबन्धुरलीलया वद्धसेतुः सुरमनूजकपिन्ध्रो रामचन्द्रः सहाय यामानूचारया कृतं दिव्यं रामाष्टकामिदं शुभं यः पठितप्रयतो भूत्वा सा श्रीरामान्तिकं व्रजीत् जय जया श्री यामुनाचार्यागतं श्रीरामप्रेमष्टकं स्तोत्रं भवते चरणारविन्दयाः अर्पणमस्तु